अथ कादंबर स्वीकरण कारिका। राजर्षि श्री भरत मुनिना रचिता। मद्वीकाया समुद्भूतो यो रसोमृत सन्निभ कादंबर इति ख्यात उदंजेह बोधकारक। कामतंत्र कलायांतु अत्यंत हितकारक। मारस्योद्बोधने दक्ष अति सामर्थ्यदायक। प्रतिकाले समुत्पन्ने योषया सहितः पुमान् तत्पानन्तु प्रकुर्वीत रसोद्बोधस्य हेतवे। रतितंत्रस्य विस्तारः पञ्चात् कार्यः प्रयत्नतः। आदौ योषां पाययित्वा अत्यन्तादरपूरकम् तत्पीतशेषन्तु रसं स्वयमादरपूर्वकम्। निघृन्नीयात्तत्समीपे अत्यन्तरुचिकारकम्। ताम्बूलादीन् भक्षयित्वा रसोद्बोधस्य हेतवे। रसोद्बोधे जायमाने आनन्दः संप्रवर्धते। आनन्दे संप्रवृद्धे तु बाह्यतन्त्रं समाचरेत्। कुचयोर्धारणं पूर्वं ओष्ठपानन्ततः परं संश्लेषणं दृढतरं कुचाच्छादनपूर्वकम्। एतद् बाह्य रतं प्रोक्तं कालाज्ञैर्भरतादिभिः। ओष्ठपानं परित्यज्य सुकीर्ण्यौ दंशयेत् पुनः। द्विचक्षतिर्यथा न स्यात् तथा दंशनमाचरेत्। पर्यायेण प्रकर्तव्यं तस्या आह्लादहेतवे। प्रादुर्भूते महानन्दे कुचग्रन्थिविमोक्षणम्। नीविबन्धस्य मोक्षञ्च सत्वरङ्कार यत्सुधीः। स्वहस्तमज्जौ संस्थाप्य अवलोकनपूर्वकम् स्वहस्तं भ्रामयेत् तत्र चक्रभ्रमणवत् स्वयं। योनिर्मुखं विदार्याथ अन्तःस्थानं विलोकयेत्। तद्व्यापारं परित्यज्य स्वक्षौमं मोचयेत् ततः। स्वशेफन्तान् दर्शयित्वा अत्यन्तादरपूर्वकम् सम्पश्य मे प्रियतमे तवानन्दस्य कारकम्। इमं शेफं त्वदीयं वै न मदीयं सुनिश्चितम्। यद्यत्कार्यमनुब्रूषे तत्सर्वन्नु करिष्यति। अतद्वाक्यमनूच्याथ मन्दञ्जङ्घे प्रसारयेत्। तत्स्थानात् किञ्चिदुत्थाय स्वजङ्घेऽपि प्रसारयेत्। लक्ष्यलक्षणयोः साम्यम् कौशल्येन विधाय च लक्षणं प्रेरयेल्लक्ष्ये नाराचस्य गतेरिव। तदिन्द्रियस्य द्वितीयं
दृढ़ं संयोजयेत्ततः क्षणद्वयमितं कालं तावन्मात्रं स्थिरो भवेत् चञ्चलो न भवेत् किञ्चित् न च ताञ्चालयेत् पुनः योगे आरूढवत् तूष्णीम् एकमुद्रां समारभेत् अपूर्वहनोर्घातोर्यद्व्यापारं प्रचक्षते तद्व्यापारं ततः कुर्यात् मन्दं मन्दं सुनिश्चलं ततः किञ्चिद्दृढतरम् आघातं कर्तुमारभेत् किञ्चिद्दृढतराघातात् दृढाघातं प्रकल्पयेत् शिश्नं निष्कामस्य तत्पश्चात् पृथग्रूपो भवेत् पुनः क्षणमात्रं स्थिरो भूत्वा दुग्धपानं तु कारयेत् सापि योषा तदोत्थाय वसनं परिधाय च मूत्रादिकं ततः कृत्वा पुनः खड्वां समाश्रयेत् द्राक्षादीनां भक्षणञ्च यथा लाभं समाचरेत् भर्त्रा यद्यदीयते वस्तुजातं तत्सर्वस्वं भक्षयेत् प्रीतिपूर्वं तस्मै या रोचते नर्मचेष्टा तान्तां क्रीडां दर्शयन्तो विजर्रुः एवं तु प्रथमे यामे नर्मक्रीडां विधाय च पुनः खद्वां समारोढुम् उद्योगम् उपचक्रमे प्रथमक्रीडयात्यन्तं श्रमेण परिपूरितः मन्दवायुरपेक्षावान् धर्म घर्मस्वेदापनुत्तये हस्तेन व्यजनं धृत्वा भ्रामयामास सर्वतः क्षणमात्रं स्थिरो भूत्वा घर्मस्वेदं प्रमार्य च शीतलेनानिलेनैव सन्तुष्टोऽभूत् गतव्यथः श्रीचन्दनस्यानुलेपं स्वशरीरे च कारयेत् योषायः द्वौ कुचौ धृत्वा अतीव दृढवत् तमा कुचयोर्लेपनं चक्रे उष्मबाधानिवृत्तये वराङ्गस्य प्रदेशेऽपि लेपनं कारयेत् सुधीः लेपनेन तु सायोषा अतिसन्तोषिता भवत् प्रियोपरि परां प्रीतिं प्रकुर्वाणा उवाचः हे प्रिय शृणु मे वाक्यं मद्वाक्यं शृणु सादरं तवोपरि प्रसन्नास्मि किञ्चिद्विज्ञापयाम्यहं श्रीचन्दनस्य लेपेन ममानन्दो महानभूत् अतनुव्याधिनात्यन्तं शरीरं दुः खितं मम अत्युष्णतावराङ्गेऽस्मिन् सञ्जाता बहु वर्तते शीतलस्योपचारेण अत्यन्तं सुखमश्नुते
तद्वाधाय विनाशार्थम पुनर्निर्धुवनं कुरु। क्रियमाणे दिधुवने शांततां प्रतिपत्स्यते। मत्स्यमीपे समागच्छ कुचयोर्धारणं कुरु। ओष्ठस्य दंशनं कार्यं मंदं दृढतरन्नतु। निष्पीडनं दृढतरं कुचे कार्यं प्रयत्नतः। कुचयोस्मर पीडातु अत्यन्तं संप्रवर्धते। तत्पीडायाः प्रशान्त्यर्थं कुचे निष्पीडनं कुरु। स्मरस्य मन्दिरं तस्मिन् कण्डूतिर्बहु दृश्यते। तस्य विनाशनार्थाय यथेच्छं त्वं भजस्व माम्। उपरिष्टात् समागच्छ अधस्तात् किन्नु तिष्ठसे। परिष्वजयथेच्छं माम् ममाह्लादस्य हेतवे। आलिङ्गने ममात्यन्तम् आनन्दः संप्रवर्धते। झटिति त्वं समागच्छ मां परिष्वज हे प्रिये। इति वाक्यं तदा श्रुत्वा तत्सर्वं कर्तुमुद्यतः। कुचयोर्धारणं चक्रे यथा उक्तं तया तथा। आरुरोह ततः पश्चात् तल्पस्योपरि संस्थितः। तस्य वाम प्रकोष्ठे तु स्वशेफं संप्रसार्य च। तल्पतः किञ्चिदुत्थाय सुदृढं परिषस्वजे। स्वकीयेन हृदातस्याः कुचौ संयोज्य यत्नतः। अधरोष्ठररसोद्गीर्णम् अनङ्गस्य विवृद्धये। चकारस्मरसन्तप्तस्तत्प्रियोऽतिविचक्षणः। स्वाधिष्ठाने तु निर्लोमे दर्शनं कर्तुमुद्यतः। सुधारसस्य तत्स्थानं वर्णितं भरतादिभिः। यथेच्छन्तां सुधां पीत्वा आनन्दे मज्जितो ह्यभूत्। द्वितीयमाहवं कर्तुं तस्या सन्तोषहेतवे। तस्य आज्ञामनुप्राप्य नीवीबन्धं विसृज्य च। उत्तानभूतान्तां कृत्वा जङ्घे उत्थाप्य यत्नतः। तूर्णं स्वशिश्नं निष्कास्य योनिचित्रे प्रवेशयेत्। कादम्बरप्राशनेन अतिसङ्कुचितं बिलं प्रवेशनहृदञ्चेस्तु न योग्यं दृढवत्तमम्। अत्यन्तव्यवसायेन प्रवेशं च चकारसः। कृते प्रवेशे तस्य तस्यै पीडा बभूवः। मुञ्च मुञ्च प्रियोत्तिष्ठ मेढ्रनिष्कासनं कुरु। न शके तां व्यथां सोढुम् उदञ्जेः कठिनत्वतः। किञ्चिद्विश्रम्य तत्पश्चात् तत्प्रवेशनं कुरु प्रिय। सुगन्धिद्रव्यसम्मिश्रं स्नेहलेपं कुरु प्रिय। लेपने क्रियमाणे तु
व्यथा न स्याच्छृणु प्रिय उदंजेह कठिनत्वाच्च यष्टिवत् प्रतिभासते संदेहं मा कुरुष्वेति सत्यमेव वदाम्यहम्। एतद्वाक्यं प्रियायास्तु श्रुत्वा किञ्चिद्विहस्य च अङ्गीकृत्याथ तद्वाक्यं शिष्णं सुनिरकाशयत्। उक्तं यथा तथा चक्रे तस्य सन्तोषहेतवे शेफे निष्कासिते तस्मात् निर्व्यथा सा बभूवः। बाह्यतन्त्रं कुरुष्वेति न बृहत्तन्त्रमचार आचर। बाह्यतन्त्रं कुरुष्वेति न बृहत्तन्त्रमाचर। कलामात्रं प्रतीक्षस्व पश्चात् कुरु यथोचितम्। बाह्यतन्त्र मम प्रीतिर् अधुना संप्रवर्तते बृहत्तन्त्रे न मे प्रीतिर् वर्धते बाह्यतन्त्रवत्। अंजी प्रदेशे महती व्यथा मां परिबोधते। नागवल्लिदलेनैव सेकं कुरु ममेप्सितं तेन सेकेन महति व्यथा नाशं गमिष्यति। व्यथा नाशे पुनस्त्वन्तु पूर्ववत् कर्तुमर्हसि। अधुना मा कुरुष्वेति यावत् पीडा व्यपोहनं मत्समीपे समागच्छ मां परिष्वज हे प्रिय। यथा मां सुखमेधेत तथा कार्यं प्रयत्नतः। तवोदञ्जेर्धारणे तु मन्मनीषा प्रवर्तते कियद्दीर्घं कियत्स्थूलं तत्पश्यामि सुनिश्चितं। हस्ते धृत्वा स्रपिष्यामि यो नः पीडां गमिष्यति। अन्यत् किञ्चित् न याचेहं एतावान् मे मनोरथः। इति प्रिया मुखाच्छ्रुत्वा तत्सर्वं कर्तुमुद्यतः। हे प्रिये शृणु मे वाक्यं तव सन्तोषदायकं। तव यद्रोचते कर्तुं तत्कुरुष्व यथेप्सितम्। जाग्रद्रूपस्तु मे शेफः अत्यन्तं दृढवत्तरः। यष्टिवत्कठिनो दक्षः यो नौ गन्तुं समुत्सुकः। त्वमेवैनं धारयस्व लज्जं मा कुरु सर्वथा। स्वकीयवस्तुग्रहणे याच्चया किं प्रयोजनम्। निःशङ्कं त्वं गृहाणे मं स्वहस्ते धारय प्रिये। तत्रोपायं प्रवक्ष्यामि तथा कुरु सुमध्य मे। मया परिहिते क्षौमे त्वं हस्तं संप्रसारय। जाग्रद्रूपस्त्वत्प्रियोऽसौ क्षुत्पिपासा समन्वितः। तत्र तिष्ठत्युर्ध्वमुखः तं ग्रहाण यथोचितं। विचालयेथास्तस्य त्वमत्यन्तानन्दपूर्वकम्। चालने क्रियमाणेऽपि पीडानाशो भविष्यति। यथा प्रियेणोपदिष्टं सा तथैव चकारः। स्वहस्तेन भ्रामयन्ति पश्यन्ति तं पुनः पुनः।
भ्रमणस्य सुखेनैव सुष्वापशयने तदा गाढया निद्रया व्याप्तां स्वप्रियामवलोक्य सः कामोद्बोधेन संतप्तः मैथुनायोद्यतो भवत् आभ्यन्तरीयं वसनं चटित्युन्मुच्चयत्नतः तस्य जङ्घे समुत्थाप्य योन्यां शिष्णन्यवेशयत् प्रवेशे क्रियमाणेऽपि प्रवेशो नैव जायते सूक्ष्मत्वाद्योनिच्छिद्रस्य मुखमात्रन्यवशेषयत् आधिक्येन प्रवेशे तु असमर्था भवत् प्रिया सुगन्धिस्नेहलेपेन कृत्स्नन्तत्र न्यवेशयत् स्वापच्छलेन सुप्यन्ती एतत् सर्वं विजानति स्वादद्बोधस्ततो जातो आनन्दो विवृधे तदा अतिसन्तोषतां प्राप्ता शेफे प्रवेशिते सति तदा निद्रां परित्यज्य प्रियं प्रति उवाचः हे प्रिये शृणु मे वाक्यं ममानन्दः प्रवर्धते उदञ्जेस्तु प्रवेशेन मुखं योनिर्विदीर्यते आनन्दस्यातिरेकत्वात् कृत्स्नं शिष्णं प्रवेशय आघातं दृढवत् देहि कामपीडानिवारयकम् अल्पघातं मा कुरुष्व आनन्दो न भवेत् ध्रुवम् अत्यानन्दस्य बोधार्थं दृढाघातं कुरुष्व मे रेतसः स्खलनं यावत् तावत् कालं कुरुष्व मे चिरेण रेतस्खलनं कालेन कुरु हे प्रिय मुहूर्तयत्र पर्यन्तं यथेच्छं खण्डनं कुरु यावन्मे कामशमनं तावत् त्वं कुरु खण्डनं कामस्य शमने जाते मां परित्यज्य हे प्रिये एतद्वाक्यमनूचाथ स्वजङ्घे प्रससारसा बाहू ऊर्ध्वातरौ कृत्वा शिरः पार्श्वे निधाय च कुचौ प्रकाशितौ कृत्वा सुष्वापमैथुनेच्छया ततः प्रिय उत्थितो भून् मैथुनाय त्वरान्वितः परिधानं विनिर्मुच्य शिष्णं निष्कास्य यत्नतः सुखामोदेन स्नेहेन मुखं शिष्णस्य हेतुना उभयोर्लेपनं चक्रे योनिः शिष्णस्य चैव हि तस्मात् प्रवेशितस्तेन शिष्णो दृढतरः पुमान् अभ्यन्तरं जगामौच्चैः यावत् सर्दि गृहदेवधि शुक्रपातस्य यत्स्थानं तेन स्थानेन सङ्गतः तस्मिन् काले प्रियायास्तु आनन्दो ववृधे परं भावुकस्याप्य विषयम् अनिर्वाच्यं रसप्लुतं तदा चकार सायोषा आनन्दस्यातिरेकतः नेत्रे निमील्य भणितं मन्दं मन्दं चकारः अनेकरूपभणितं प्रियस्य प्रीतिकारकं नानाविलासरचितं रसस्योद्बोधकं तथा नानाविलासरचितं रतिकाले प्रकुर्वती
अत्यानंदेन संयुक्ता हर्षयंती प्रियं प्रति प्रियस्तु कामरभसाद अत्याघाते समुत्सुकः प्रियामानन्दयामास स्मरकाले प्रियसुहृत् अनेन स्मरयागेन संतुष्टौ तौ बभूवतुः अत्याघातं प्रकुर्वाणो रेतस्खलनहेतवे अतीवव्यवसायेन योन्यां रेत अपातयत् रेतसः पतने जाते आनन्दाद्भ्रंशितो ह्यभूत् तस्मिन् काले तु योषाया अत्यानन्दो बभूवः प्रियं संश्लेषणं चक्रे अत्यन्तं दृढवत्तमम् योनिद्वारे तद्वीर्यं पपौ सामदविहूला प्रियोऽत्यन्तं परिश्रान्तस्तस्मिन् रतिमहोत्सवे आघाते असमर्थश्च वीर्यपातस्य हेतुना पुनर्निधुवनं कर्तुम् असमर्थो बभूवः अतीवारुचितां प्राप्तः मैथुनानन्दपूरणात् प्रियां त्यक्तं मतीं चक्रे तत्रेच्छाया अभावतः तूर्णं शिश्नं विनिष्कास्य पश्चादुपविवेशसः तल्पस्य पश्चिमे भागे अत्यन्तं स्वेदपूरितः हस्तेन व्यजनं धृत्वा भ्रामयामास सर्वतः स्वेदप्रशमनार्थाय श्रमबाधनिवृत्तये अतिसन्तोषतां प्राप्तः व्यजनोत् पन्नवायुना मुहूर्तदिष्टपर्यन्तम् उपविष्टो बभूवः आधाववायुं सङ्गृह्णन् श्रमेण रहितो ह्यभूत् प्रस्वेदाल्लुप्तमभवन् व्यजनोत्पन्नवायुना तत उत्थाय तरसा तत्समीपे समागमत् समाश्लिष्य पुनस्तां वै बाहुभ्यां सत्वरं भृशम् पुनः सुष्वापशयने श्रमबाधनिवृत्तये तस्य ऊर्वोपरि स्वीयां ऊरुन्द्राक्विनिपात्य च कण्ठेन कण्ठं संयोज्य सुष्वापशयने तदा अधरस्य रसोद्गीर्णं श्रमबाधनिवृत्तये अनुक्षणं प्रकुर्वाणो कुचमर्दनपूर्वकं पूर्ववत्कामसदने निर्लोमे गौरवर्णके स्वशेफं भ्रामयामास तस्य सन्तोषहेतवे निद्रया तावभिव्याप्तौ भोगेच्छारहितावुभौ कामवार्तां प्रकुर्वाणौ उभौ तौ जम्पतीमिथः सुरतस्य श्रमेणैव उभौ सुषुपतुश्चित्रात् तल्यदिष्टे सम्प्रवृत्ते उत्थिता सा भवत्तदा तन्तल्पं सम्परित्यज्य अधो गन्तुं प्रचक्रमे प्रियस्तु निद्रया व्याप्तश्रमेण परिपूरितः सुषुप्त्यवस्थां सम्प्राप्तः अनुसन्धानवर्जितः तादृक्प्रियं परित्यज्य जगामरतिमन्दिरात् श्वश्रादानां
सन्निधाय श्वश्रादानां सन्निधाने गत्वा सन्निहिता भवत् तया श्वश्रा यद्यदुक्तं तत् सर्वं कर्तुमिच्छति अन्यत् सर्वं गार्ह्यजातं तत् सर्वं कर्तुमिच्छति स्वहस्ते मार्जनीं धृत्वा गृहं सम्मार्जयत् तदा देवस्य मन्दिरं पूर्वं पश्चादन्यत् गृहान्तरं लेपनं गोमयेनैव कुर्वती गृहशुद्धये चक्रादीनां लेखनञ्च कुर्वती देवमन्दिरे व्रीहिपिष्टेन देहल्यां शङ्खचक्रादिलिख्यति देवस्य सन्निधाने तु गोवत्सादीन विलिख्यति वृन्दावनं तुलस्यास्तु लिख्यति देवमन्दिरे इत्यादिकं कर्म जातं सर्वं सम्पाद्य यत्नतः लघुशङ्कां बृहच्छङ्कां कर्तुं मनसि शङ्किता पुरीषोत्सर्ज न गृहे जगामाति त्वरितान्विता इत्यादिकं कर्म जातं सर्वं सम्पाद्य यत्नतः स्थानं कर्तुं मतिञ्चक्रे शरीरस्य विशुद्धये प्रियोऽपि पश्चाद्बुभुदे यथार्थज्ञानपूर्वकं न दृश्यते प्रिया तत्र कामेनात्यन्तपीडितः तथापि निग्रहं कृत्वा इन्द्रियाणां परस्परम् अपीडितमिवात्मानं मन्यते जनसंसदि एवं निरन्तरं तेषां रतितन्त्रं प्रचोदितम् ऐश्वर्यवृद्ध्यायुक्तानाम् अयुक्तानां निषेधितम् स्त्रीपुंसुखितोरेतद् उक्तं कर्म सुखावहम् न चान्येषां निर्धनानां न चान्येषां स्त्रीपुंसुखितोरेतद् उक्तं कर्म सुखावहम् न चान्येषां निर्धनानां एतन्मार्गं प्रकाशितं मीनकेतनजन्यस्य रूपमेतत् प्रकाशितम् एतत् स्वरूपं यो वेत्ति स पुमान् मन्मथः खलु कृतस्थल्यसमायोषा ईदृश्या कुरुते रतिम् उभौ देवांशसम्भूतौ नान्यौ मानुषविग्रहौ प्राक्तनीयस्य तपसः फलमेतत् प्रकाशितं वात्स्यायनीयसूत्रस्य तात्पर्यार्थनिरूपणं कादम्बरस्यैकपद्यां यथावत्तत् प्रकाशितम् कादम्बरस्य तात्पर्यात् अर्थज्ञानं न दृश्यते ऊर्वश्याधिष्ठिताल्लोकात् प्रच्युतो भवति क्षणात् वात्स्यायनपरिज्ञानम् आवश्यकतया स्मृतं श्रौते स्मार्ते परिज्ञाते विख्यातं श्रेष्ठवत्तमं सायुज्यादिफलं चात्र सूत्रकारेण कीर्तितम् एतच्छास्त्रपरिज्ञानम् आवश्यकतया स्मृतं वेदाध्ययनवच्छास्त्रम् एतच्छास्त्रं प्रकीर्तितं तस्माच्छास्त्रं समभ्यं
अभ्यस्य कामक्रीडां समारभेत् अपत्यं सकलं पूतं भवतीति निगद्यते वेदेन सर्वविदुषा कर्ममात्रेषु दर्शनात् तस्मात् कादम्बरं सूत्रं पठितव्यं द्विजैः सदा ब्रह्मलोकेषु वसतिं प्राप्नोति स पुमान् ध्रुवं यद्यत् कामयते लोके तत्तत् प्राप्नोति स ध्रुवं वैकुण्ठलोके वसतिं प्राप्नोति स स्थिराध्रुवम् इति श्रीराजर्षिवर्येण नर्मरहस्य द्रष्टा भरताख्येन कृतं कादम्बरसूत्रस्य तात्पर्यार्थप्रकाशकं कारिकाविवरणं समाप्तिमगमत्।